ताप तुम्हारा पर सिद्ध जगत उजियार, साधु संत के तुम रखवार, असुर निकंदन राम दुलारे। अष्ट सिद्धि निधि के दाता, सब दीन दानो की माता, राम रसायन तुम्हारे पास सदा, रघुपति के दासा, तुम्हारे मंत्र भवन को आ तुम्हारे वचन राम को पावे, जन्म जन्म के दुख विसराय, अंत काल रघुवर पुर जय हनुमान भक्त कहाई। गौरी देवता जीतन धरई, हनुमत सर्व सही सर्व सुख करई, संकट कटे मिटे सब पीर, जो सुमिर हनुमंत बले हनुमंत बल वीरा। जय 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 हनुमान गोसाई, कृपा करहु गुरुदेव की नाई। जो सतवार पाठ कर कोई, छूटि बंदी महासुख होई। जो यह पढ़े हनुमान चालीसा, होई सिद्धि साखी गौरीसा। तुलसीदास सदा हरि चेरा, की नाथ हृदय मोह। पवन तनय संकट हरण, मंगल मूर्ति रूप, राम लक्ष्मण सीता सहित हृदय बसहु सुरभूप। ओम अग्निपंचाक्षर मंत्र। सौगर्भ्यंत सैव मुख। ओम अग्नि पंचाक्षर मंत्रस्य कौन्तौराक्षरुषि त्रिष्टुगात्री छन्द अग्निर्देवतां बीजमं शक्तिं दधीच गोत्रं घृतकरलपरपरं होम कर्मणे अग्निर्चने अग्निजुगः। ओम ओम अंगुष्ठाभ्यां नमो हृदयाय नमः ग्रन्थर्जनिभ्यां स्वाहा, शिरसे स्वाहा। ओम ऐं मध्यमाभं वसरसि खर्वसटं नमनामिकाभ्यां हुं कवचास्त्रापण दधीच गोत्रं घृतकरलपरपरं होम कर्मणे अग्निर्चने अग्निजुगः। ओम शैव नामाग्नय नमः, शैव नामाग्निमावाहयामि, शैव नामाग्नय उत्तरागच्छ, शैव नामाग्नय आसनं नमः, शैव नामाग्नय पादासनं नमः, शैव नामाग्नय पाद्यं नमः, शैव नामाग्नय अर्घ्यदकं स्वाहा, शैव नामाग्नय गन्धं नमः, पुष्पाणि भूषणधूपं स्वादीपं नमः, धूपदीपार्थ्याद्युक्तं घृतकल्लोलकष्टमृतनैवेद्यं स्वाहा। इदं शैव नामाग्नाय। ओम विष्णुर्पुण्याहं पुण्याहं एवमस्तु विज्ञापमुच्यतं गोब्राह्मणेभ्यो शुभं भवतु राज्ञं प्रदानं शान्तिर्भवतु गोत्रज कश्यप गोत्राय मधुस्मिता दासिंहस्य सपरिवारवर्गाणां सर्वमङ्गलप्राप्तिनिमित्तं शरीरारोग्यनिमित्तं धनधान्यगोपधन लक्ष्मी यश कीर्ति ऐश्वर्यवृद्धि निमित्तं हनुमत हनुमन्तये प्रीतये नवाहुति यज्ञ होम कर्मारंभ क्रियते तदित्यादि। तळे पकाई दियो। ओम भू स्वाहा इदं भूः, ओम भुवः स्वाहा इदं भुवः, ओम स्व स्वाहा इदं स्वः, ओम भूर्भुवः स्व स्वाहा इदं भूर्भुवः स्वः, ओम त्वन्नाग्ने वरुणस्य विद्यं देवस्य हेडवशिष्टादशिष्टवह्नितमः स्वसूञ्चान विश्वदिं सगुंसि प्रमुग्धस्मात् स्वाहा इदं अग्निवरुणाभ्यं। ओम सतनाग्ने मम भवति निदिष्टविष्टवाख्यानं वरुणराणविः मणिकं सुवनिधि स्वाहा इदम् अग्निवरुणाभ्यां। ओम अष्टगणशनविषष्टिं पाष्टं सत्रमितमस्य गणदेहनं वहनविशतविशतगुं स्वाहा इदं अग्नये। ओम जेते सातं वरुणजे सहस्रपदज्ञापाशविततमहन्तति वृणत्य सवितत विष्णुर्विसंचनमरुतः स्वर्गः स्वाहा इदं वरुणा सवित्रविष्णुदेवेभ्यमरुभ्य सत्यभ्यः। ओम उदुतमं वरुणं पाशमस्मदवादविमध्यमग्निस्रोधातमादित्यव्रतितमनागसवितश्याम स्वाहा इदं वरुणाय। ओम प्रजापतये स्वाहा इदं प्रजापतये नवाहुति यज्ञ होम कर्म तत्कृतं तत्सुकृतमस्तु इष्टदेवादेवी यज्ञ होम कर्मारंभ क्रियते इत्यादि। ओम भू स्वाहा इदं भूः इदं अग्नये। ओम भुवः स्वाहा इदं भुववायव्ये। ओम स्व स्वाहा इदं स्वसूर्याय। ओम भूर्भुवः स्व स्वाहा इदं अग्निवायुसूर्येभ्यः। ओम त्वन्नग्निवरुणस्य विद्यं देवस्य हेडवशिष्टदशिष्टवह्नितमसुसुचान विश्वदिं सगुंसि। प्रमुग्धस्मत स्वाहा इदं अग्निवरुणाभ्यां ॐ शतनाग्नि वमो भवति निदिष्टविष्टवक्षणं वरुणराणभिः गुणिकं स्वनिधिः स्वाहा इदं अग्निवरुणाभ्यां ॐ अष्टगण सर्विषष्टिं पाष्टं सत्रमितमष्टगणभासनदिविसजगुं स्वाहा इदं अग्नये ॐ जते सातं वरुणय सहस्रं जज्ञापासविततमान्दतवरुणभ्य सवितत विष्णुर्विषं तन्मरुतः स्वर्गः स्वाहा इदं वरुणाय सवित्र विष्णुदेवेभ्यमरुभ्यः ॐ उदुतमं वरुणं पाशमस्मदविमध्यमगुं श्रद्धतमादित्यरततवनागसवितैष्याम स्वाहा इदं वरुणाय ॐ प्रजापतये स्वाहा इदं प्रजापतये नवाहुति यज्ञ होम कर्म तत्कृतं तत्कृतमस्ति इष्टदेवदेव यज्ञ होम कर्मारम्भ क्रियते तदित्यादि गणानन्त्वां गणापतिं हवामहे प्रियानन्तं प्रियपतिं हवामहे निरन्तं जीवतिं हवामहे वसुर्मम स्वाहा इदं गणपतये ॐ वरुणस्य स्तम्भनवासि वरुणस्य स्तम्भसर्जनिश्च वरुणस्य विदस्य धन्यसि वरुणस्य ऋतसदनमासित स्वाहा इदं वरुणाय ॐ कृष्णेन रजसा वर्तमाननि विशान्मितं वर्त्यं च हिरण्यं सन्तारभ्यं ॐ त्रातारमिन्द्रमवितारमिन्द्रमहवयहवसवसूरमिन्द्रं हयमिशक्रं पुरोहितमिन्द्रं सुश्रमघवाध्यातेन्द्रं बालिकिनमानदकस्तनं सुस्वस्थं सुर्कं सुभद्रिक्रं तिलवासे स्वाहा इदं मङ्गलमङ्गलाय इदं हनुमन्तये ॐ हं हनुमते रुद्रात्मका हुं फट् स्वाहा इदं हनुमन्तये ॐ हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा इदं हनुमन्तये ॐ हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा इदं हनुमन्तये ॐ हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा इदं हनुमन्तये ॐ रं रामचन्द्राय स्वाहा इदं रामाय ॐ लं लक्ष्मणाय स्वाहा इदं लक्ष्मणाय ॐ श्रीं सीतादेव्यै स्वाहा इदं सीतादेव्यै ॐ त्र्यम्बकं ददामहे सुगन्धि पुष्टिवर्धनं कृपारूपं विभावन्दनाथं मृत्युर्मुखमामृतात् स्वाहा इदं वरुणेश्वराय ॐ त्र्यम्बकं ददामहे सुगन्धि पुष्टिवर्धनं कृपारूपं विभावन्दनाथं मृत्युर्मुखमामृतात् स्वाहा इदं अखण्डलेश्वराय ॐ तद्विष्णु परमपदं सदा पश्यन्ति सुरयादिविपतिक्षुरादतं स्वाहा इदं जगन्नाथ बलभद्रसुभद्राभ्यां ॐ ब्रह्मण ब्रह्मण ब्रह्मवर्तस्जातवारसाजन सुरेशपति व्याधि महारथदातं स्वाहा यदि मयि न प्रचोदयात् स्वादं सावित्रिदिव्यै ॐ भूर्भुवस्व गणः पतिपुरसर गौर्यादि अष्टादशमातृगणेभ्यः स्वाहा इदं मातृगणेभ्यः ॐ चतुर्वेदाय स्वाहा इदं चतुर्वेदेभ्यः ॐ सर्वेभ्यः स्वाहा एभ्यः तं ब्रह्मा तं विष्णु तं रुद्र प्रजापति त्वमेव जगतनाथ अग्निदेव नमोऽस्तु ते। अग्निदेव। पुरावर्ते।